आदित्यस्तोत्रम् श्रीगणेशाय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः। भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुर्वेदकर्ता वेदांगो वेदवाहनः। हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। शङ्कासो भास्वान् दितिनन्दनः। ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः। कोकशोकापहर्ता च कमलाकर आत्मभूः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कायप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते स न संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः। भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुर्वेदकर्ता वेदांगो वेदवाहनः। हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। शङ्कासो भास्वान् दितिनन्दनः। ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता
दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इंद्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इंदुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान् दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इंद्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इंदुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः
भगस्त्वष्टा आर्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः
शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः
कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान् दितिनन्दनः ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान् दितिनन्दनः ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः
पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान् दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान् दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः
विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः
आदित्य सविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टा आर्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः शङ्कासो भास्वान दितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुविकर्तनः कोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कायप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् श्रीभविष्यपुराणे आदित्यस्तोत्रम संपूर्णम। प्रिय दर्शकों, रविवार के दिन शीघ्र सफलता पाने के लिए इस स्तोत्र को अवश्य श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राम।